अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वासा ऋषिः अनुष्टुप् छन्दः त्र्यम्बकरुद्रो देवता ॐ बीजं ह्रीं शक्ति क्रों कीलकं मम मनोभीष्टसिद्ध्यर्थे जपे विनियोगः। ह्रामित्यादि षड्दीर्घै षडङ्गन्यासः। ध्यानं शान्तं पद्मासनस्थं शशधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दुर्वासा उवाच प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये। अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा रुद्रो मे जाग्रतः पातु पातु पार्श्वौ हरस्तदा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुर्नासिकायां सदाशिवः वागीशः पातु मे जिह्वां मोष्टा पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहुंश्चैव पिनाकधृत् हृदयं मे महादेवा ईश्वरो व्यात् स्तनान्तरं नाभिं कटिं सवक्षश्च पातु सर्व उमापति बाहुमज्जान्तरं चैव सूक्ष्मरूपः सदाशिवः सर्वं रक्षतु सर्वेशो गात्राणि च यदाक्रमं वज्रशक्तिधरं चैव पाशाङ्कुशधरं तदा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सञ्जायां राजभवने विरूपाक्षस्तु पातु मां शीतोष्णादकालेषु तुहिनद्रुमकण्टके निर्मनुष्ये समे मार्गे त्राहि मां वृषभध्वज इत्येतरुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं ममाख्यातं समासेन भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यादि लभते विद्यां धनादि लभते धनं कन्यादि लभते कन्यां न भयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षादि मोक्षमाप्नुयात्। त्राहि त्राहि महादेवा त्राहि त्राहि त्रयीमया त्राहि मां पार्वतीनादा त्राहि मां त्रिपुरान्तका। पाशं खट्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि मां भक्तवत्सला। त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव। त्वं बुद्धिश्च यदा सदा। ज्वरभयं चिन्ति सर्वज्वरा भयं चिन्ति ग्रहभयं चिन्ति सर्वशत्रून्निवर्याप्ति सर्वव्याधिनिवारकम्। अस्य रुद्रलोकं स गच्छति श्रीरुद्रलोकं स गच्छत्योन्नम इति। इति श्रीस्कान्दपुराणे दुर्वासः प्रोक्तं श्रीरुद्रकवचम्।